श्रीगणेशाय नमः श्रीगुरुभ्यो नमः श्रीमात्रे नमः कमलापुरवासाय वेदशास्त्रकलात्मने रामस्वामितनूजाय नमः श्रीमुत्तुस्वामिने श्रीमुत्तुस्वामिदीक्षितार्विरचित शनैश्चरस्तोत्रम् दिवाकरतनूजं शनैश्चरं धीरतरं सन्ततं चिन्तयेऽहं भवाम्बुनिधौ निमग्नजनानां भयङ्करम् अतिक्रूरफलदं भवानी स भूतभक्तिमतां अतिशयशुभफलदं कालाञ्जन कांतियुक्तदेहं। कालसहोदरं काकवाहं। नीलां सुक नीलरत्नभूषणालङ्कृतम् मालिनी विनुत गुरुगुहमुदितं मकरकुम्भरासिनाधं तिलतैलमिश्रितान्नदीपप्रियं दयासुधासागरं निर्भयं कालदण्ड परिपीडित जानुं कामितार्धफलद कामधेनुम् कालचक्रभेदचित्रं कल्पितछायादेवी सोनुं देशं क्षेमं उडलि धर्मं रक्षिम्पलि